साप्पास्यं भास्यमीशे साप्पास्यमिदमिदं भास्यमीशे साप्पास्यमिदं भास्यमिदमिदं भास्यं भास्यमिदको सर्पको सर्पमिदं भास्यं भास्यमिदको सर्पं Iraggo sarpaggo sarpamidamidaggo sarpam jatyat sarpamidamidaggo sarpam jata sarpam jatyat sarpaggo sarpam jatkin kin jat sarpaggo sarpam jatkin jatkin kin jatyat kin cha kin jatyat kin cha Kincha cha kincha jagatyan cha kincha jagatyam cha jagatyan cha jagatyan jagatyan cha jagatyan jagata jagatyan jagatyan jagata jagariti jagata Natyakte भुञ्जीता भुञ्जीतास्त्यक्ते नत्यक्ते न भुञ्जीताः त्यक्ते न भुञ्जीता भुञ्जीतास्त्यक्ते नत्यक्ते न भुञ्जीता मा भुञ्जीतास्त्यक्ते नत्यक्ते न भुञ्जीता मा भुञ्जीता मा भुञ्जीता भुञ्जीता मा गृधो मा भुञ्जीता भुञ्जीता मा गृधः मा गृधो मा गृधः कस्य गृधो मा गृधः कस्य गृधः कस्य गृधो गृधः कस्य स्मृत् कस्य गृधो गृधः कस्य स्मृता कस्य स्मृत् कस्य स्मृद्धानान्धानग्रस्मृत् कस्य स्मृद्धानां स्मृद्धानान्धानग्रस्मृत् स्मृद्धानां धानामिति धानां कुर्वन्नेवैव कुर्वन्नेवेह कुर्वन्नेवेह एवेह हैवैवेह कर्माणि हैवैवेह कर्माणि इह कर्माणि हेह कर्माणि जिजीविकेत् कर्माणि हेह कर्माणि जिजीविकेत् कर्माणि जिजीविकेत् कर्माणि जिजीविकेत् शतं जिजीविकेत् कर्माणि जिजीविकेत् शतं जिजीविकेत् शतं जिजीविकेत् शतको समाः शतं जिजीविकेत् शतको समाः शतको समाः शतको समाः समारिति समाः एवं त्वयि त्वच्चैवमेवं त्वयि नानत्वच्चैवमेवं त्वयि त्वयि नान्यथा त्वयि नान्यथा नान्यथेत इतोऽन्यथा नान्यथेतः अन्यथेत इतोऽन्यथान्यथेतोऽस्त्यस्ति इतोऽस्त्यस्ति
इतोऽस्ति न नास्ति तदितोऽस्ति न अस्ति न नास्त्यस्ति न कर्म कर्म नास्त्यस्ति न कर्म न कर्म कर्म न कर्म लिप्यते लिप्यते कर्म न कर्म लिप्यते कर्म लिप्यते लिप्यते कर्म कर्म लिप्यते नरे नरे लिप्यते कर्म कर्म लिप्यते नरे लिप्यते नरे नरे लिप्यते लिप्यते नरे नर इति नरे असृजा नाम नाम सृजा असृजा नाम ते ते नाम सृजा असृजा नाम ते